सुमन्थयति यन्ताराज्ञन्तासि यमनो धत्तासि धरुणैत्याः रूपमेवास्त्यैतन्महिमानं याचष्टे कृष्यैत्वा क्षेमायत्वा रय्यैत्वा पोषायत्तेत्याः आशिषमेवैतामाशास्ते स्वगात्वा देवेभ्य एवैनग्स्वगा करोति स्वाहा त्वा प्रजापतयत्याः प्राजापत्यो वाश्वः यस्या एव देवताया आलभ्यते तयैवैनगो समर्थयति यः पितरनुजायाः पुत्रः स पुरस्तान्नयति यो मातरनुजायाः पुत्रः स पश्चान्नयति विश्वञ्जनेवास्मात् पाप्मानं विगृहतः यो अर्पन्तं जिघागुं सतितमभ्यमेति वरुण इति श्वानं चतुरक्षं प्रसोदि परोमर्दः परश्वे विशुनश्च रक्षस्य